श्रीचक्ररासुनिलयेषु सुचन्द्रदूरे सिञ्जानमञ्जुमयञ्जितमेकलाढ्ये मञ्जेरकुञ्जितपदे मधलोलनेत्रे मन्दाकिनी नमसुधारसमन्तहार मन्दाचमन्तमधुराख्यसमुन्दराख्ये मन्दारुभक्तवलरे तव सुप्रभातम् नमः सोमाय च रुद्राय च नमः सान्द्राय च अरुणाय च नमः सङ्गाय च पशुपतये च नमः रुद्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हंसे चानीयते च नमो भृग्नेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च आम्राज्यं भोज्यो